ऑब्जेक्ट रचना विषयस्य पाठे युष्माकं स्वागतम्। पाठेऽस्मिन् वयं रेफरेन्स वेरिएबल, ऑब्जेक्ट इत्येतेषां रचना अपि च ऑब्जेक्ट इत्येतेभ्यः मेमोरी वितरणम् एतान् विषयान् ज्ञास्यामः। वयमत्र उबुन्तु वर्जन 11.10 ओस्, जावा डेवलपमेंट किट 1.6, एक्लिप्स 3.7.0 चोपयुञ्ज्महे। पाठमिमम् अनुसर्तुं यूयम् एक्लिप्स उपयुज्य क्लास रचनां जानीयात। न ज्ञातं चेत् अधो निर्दिष्टं जालपुटं पश्यन्तु www.spoken-tutorial.org। वेरिएबल मेथड च मिलित्वा क्लास इत्यस्य मेम्बर सम्भवतीति वयं ज्ञातवन्तः। क्लास अस्य मेम्बर्स् इत्येतानि एक्सेस् कर्तुम् अस्माभिः ऑब्जेक्ट रचना करणीया। वयमधुना किं नाम ऑब्जेक्ट इति पश्यामः। ऑब्जेक्ट तु क्लास इत्यस्य इन्स्टेन्स् वर्तते। प्रत्येकमपि ऑब्जेक्ट स्वस्यैव स्थितिस्वभावाभ्यां युक्तं वर्तते। पूर्वतनपाठोक्तं मनुष्याणां क्लास इत्युदाहरणं ज्ञापयतु। ऑब्जेक्ट्स् स्वस्य स्थितिं फील्ड्स् अथवा वेरिएबल मध्ये सङ्ग्रहं कुर्वन्ति। ते मेथड्स् द्वारा तेषां स्वभावं दर्शयन्ति। वयमधुना रेफरेन्स वेरिएबल विषयं ज्ञास्यामः। जावा मध्ये वयम् 8 सङ्ख्याकान् प्रिमिटिव् डाटा टाइप विषयान् ज्ञातवन्तः। अन्यान् सर्वान् ऑब्जेक्ट इति कथ्यन्ते। यत् वेरिएबल ऑब्जेक्ट इतीदं सूचयति तत् रेफरेन्स वेरिएबल इति उच्यते। वयमधुना पूर्वतन ट्युटोरियल् मध्ये रचितं स्टुडेन्ट् क्लास इतीदं प्रति गच्छामः। आदौ क्लास इत्यस्मात् मेन् मेथड इदं निष्कासयामः। सञ्चिकां रक्षितुं Ctrl अपि च S कीलके नुदतु। अधुना तस्मिन्नेव प्रकल्पे टेस्टस्टुडेन्ट् इति अन्यदेकं क्लास रचयतु। तदहं पूर्वे एव रचितवान् अस्मि। अस्मिन् क्लास मध्येऽहं मेन् मेथड इतीदं प्राप्तवान् अस्मि। अधुना मेन् मेथड मध्ये स्टुडेन्ट् क्लास इत्यस्य ऑब्जेक्ट एकं रचयाम। तदर्थं मेन् मेथड मध्ये स्टुडेन्ट् स्पेस् स्टड1 समं न्यू स्पेस् स्टुडेन्ट् इति टङ्कयित्वा ब्रेकेट् उद्घाट्य पिधाय सेमिकोलन् नुदतु। एवं वयं स्टुडेन्ट् क्लास इत्यस्य ऑब्जेक्ट एकं रचितवन्तः। अत्र स्टुडेन्ट् इतीदं रचितव्यस्य क्लास अस्य नाम। स्टड1 इतीदं स्टुडेन्ट् क्लास इत्यस्य ऑब्जेक्ट इतीदं सूचयमानः एकं रेफरेन्स वेरिएबल अस्ति। अपि च न्यू इति कीवर्ड् यदस्ति तत् रचयमाणाय ऑब्जेक्ट इत्यस्मै मेमोरी मध्ये स्थलं कल्पयति। स्मर्यतां यत् स्टड1 इतीदं स्टुडेन्ट् क्लास इत्यस्य ऑब्जेक्ट न इति। एतत् रचितस्य नूतनस्य ऑब्जेक्ट इत्यस्य रेफरेन्स इतीदं प्राप्तवदस्ति। अधुना स्टड1 इतीदं किं प्राप्तवदिति पश्यामः। तदर्थम् अग्रिमपङ्क्तौ सिस्टम् डॉट आउट डॉट प्रिंटल्न ब्रैकेट मध्ये डबल कोट्स अन्तः स्टड1 कंटेन्स् स्पेस् धनचिह्नं स्टड1 इति टङ्कयित्वा सेमिकोलन् नुदतु। अधुना सञ्चिकां teststudent.java इति रक्षित्वा रन् करोतु। एतानि फलितानि प्राप्नुमः। अत्र अतः स्टुडेन्ट् इतीदं नूतन ऑब्जेक्ट युक्तस्य क्लास इत्यस्य नाम। द्वितीयं तु रचितस्य नूतन ऑब्जेक्ट इत्यस्य मेमोरी एड्रेस वर्तते। स्टड1 इदमुपयुज्य स्टुडेन्ट् क्लास इत्यस्य फील्ड्स् मेथड्स् च एक्सेस् कर्तुं शक्नुमः। आगामी पाठेषु इदं ज्ञास्यामः। अहमधुना स्टुडेन्ट् क्लास इत्यस्य अन्यदेकं ऑब्जेक्ट रचयामि। तदर्थं स्टुडेन्ट् स्पेस् स्टड2 समं न्यू स्पेस् स्टुडेन्ट् इति टङ्कयित्वा ब्रैकेट् उद्घाट्य पिधाय सेमिकोलन् नुदतु। सिस्टम् डॉट आउट डॉट प्रिंटल्न ब्रैकेट मध्ये डबल कोट्स अन्तः स्टड2 कंटेन्स् स्पेस् समचिह्नं स्टड2 इति टङ्कयित्वा सेमिकोलन् नुदतु।
रक्षित्वा रन् करोतु वयमत्र std1 अपि च std2 अन्यदन्यत् ऑब्जेक्ट्स् रेफर् कुर्वन्तीति द्रष्टुं शक्नुमः अर्थात् std1 अपि च std2 इतीमे अन्यान्ये विद्यार्थिनौ रेफर् कुरुतः ते अन्यदन्यत् रोल नम्बर अपि च नेम् प्राप्तवती स्तः अत्र सूक्ष्मं परिवर्तनमेकं कुर्मः स्टुडेन्ट् std2 समं std1 इति टङ्कयतु सञ्चिकां रक्षित्वा रन् करोतु अधुना std1 अपि च std2 इतीमे एकमेव ऑब्जेक्ट् रेफर् कुरुतः इत्यवगम्यते अर्थात् std1 अपि च std2 इति द्वेऽपि एकमेव विद्यार्थिनं रेफर् कुरुतः तथा एकमेव रोल नम्बर अपि च नेम् प्राप्तवती स्तः एवं पाठेऽस्मिन् वयं रेफरेन्स् वेरिएबल विषयम् न्यू ऑपरेटर इत्यस्य उपयोगविधानम् अपि च रेफरेन्स् इतीमानि असाइन् कर्तुं च ज्ञातवन्तः स्वाभ्यासार्थं टेस्ट एम्प्लॉयी इति अन्यदेकं क्लास् रचयतु टेस्ट एम्प्लॉयी क्लास् इत्यस्मै emp1 इति रेफरेन्स् वेरिएबल युक्तम् ऑब्जेक्ट् एकं रचयतु स्पोकन ट्युटोरियल प्रोजेक्ट विषयम् इतोप्यधिकं ज्ञातुं कृपया अधो विद्यमानं वीडियो पश्यन्तु http://spokentutorial.org/what is a spoken tutorial एतत् स्पोकन ट्युटोरियल प्रोजेक्ट इत्यस्य सारांशं दर्शयति यदि भवतां समीपे उत्तमं बैंडविड्थ नास्ति तर्हि एतत् अवचित्य पश्यतु स्पोकन ट्युटोरियल टीम पाठमिमम् उपयुज्य कार्यशालां चालयति ये ऑनलाइन परीक्षायाम् उत्तीर्णतां यान्ति तेभ्यः प्रमाणपत्रमपि ददाति अधिकविवरणार्थं contact@spoken-tutorial.org इति अणुसङ्केते सम्पृच्यताम् स्पोकन ट्युटोरियल प्रोजेक्ट टॉक टू अ टीचर इति परियोजनायाः भागः अस्ति इमं प्रकल्पं राष्ट्रिय साक्षरता मिशन इति संस्था ICT MHRD भारत सर्वकार इत्यस्य माध्यमेन समर्थितवती अस्ति अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु वयं पाठस्यान्तं प्राप्तवन्तः अनुवादकः प्रवाचकश्च विद्वान् नवीन् भट्टः उप्पिनपत्तनं धन्यवादाः